ओम नमः परमऋषिभ्यो नमः परमऋषिभ्यः। हरिः ओम। अंतरायतिमिरोपशान्तये शान्तपावनमचिन्त्यवैभवम् तन्नरं वपुषि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं महः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। यस्यान्तन्नादिमध्यं न हि करचरणं नाम गोत्रं न सूत्रं नो जातिर्नैव वर्णा न भवति पुरुषो नानपुंसं न च स्त्री नाकारं नो विकारं न हि जनिमरणं नास्ति पुण्यं न पापं तत्त्वं नो तत्त्वमेकं सहजसमरसं सद्गुरुं तं नमामि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं युवानं वरिशिष्ठान्ते वसदृषिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपं स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। वेदान्तार्थविभासकायेतये शान्ताय सन्न्यासिने नानावादिनगेन्द्रसङ्घपवये योगीन्द्रवन्द्याय च मोहध्वान्तदिवाकराय भगवत्पादाभितां बिभ्रते तस्मै भाष्यकृते नमोऽस्तु सततं पूर्णाय बोधात्मने। अपारसच्चित्सुखवारिराशेः यस्योर्मिमात्रं भुवनं समस्तं गुहाहितं तं रमणं गभीरं चिन्ताविहीनं हृदि चिन्तयामि। देहं मृण्मयवज्जडात्मकमहं बुद्धिर्न तस्यास्त्यतो नाहं तत्तदभावसुप्तिसमये सिद्धात्मसद्भावतः कोऽहं भावयुतः कुतो वरधिया दृष्ट्वात्मनिष्ठात्मनां सोऽहं स्फूर्तितयाम् अरुणाचलशिवः पूर्णो विभाति स्वयम्। अद्य श्री गुरोः अनुस्मरण पूर्वकम् अयं गुरुपौर्णमी दिवसः आरभ्यते। गुरुपौर्णमी इति अथवा गुरुपूर्णिमा इति व्यासजयन्ती व्यपदिश्यते। यतः भगवान् वेदव्यासः साक्षात् भगवतः विष्णोः अंशः इति पुराणानि गायन्ति। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे इति। पुनः व्यासोच्छिष्टं जगत्सर्वम् इत्यपि उक्तिः अस्ति। अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः अफाललोचनशम्भुः भगवान् बादरायणः इति वदन्ति भक्ताः। बादरायणः इत्युक्ते वेदव्यासः। भगवान् वेदव्यासः एव अस्माकं अष्टादश पुराणानि
दत्वा अनुग्रहं कृतवन्तः। व्यासभगवानेव अस्माकं संस्कृतेः मूलम्। श्रीमद्भागवतमपि वेदव्यासस्यैव अनुग्रहेण अस्माकं लब्धम्। श्रीमद्भागवते वेदव्यासः अन्यानि पुराणानि लिखित्वा अतृप्तः सन् भगवन्तं नारदं पृच्छति, यतः मम शान्तिः नास्ति, महाभारतं लिखित्वापि शान्तिः नास्ति, इमानि सर्वाणि पुराणानि मया लिखितानि तथापि शान्तिः नास्ति इति। किमपि चिकीर्षा अस्ति हृदये, किमपि कर्तव्यमस्ति मम, तद् न कृतं। यतः यत् कर्तव्यं तत् कृत्वा एव मनः शान्तिमाप्नोति। कर्तव्यं कृतं, प्राप्तव्यं प्राप्तं, ज्ञातव्यं ज्ञातं, धन्योऽस्मि इति हृदये शान्तिः प्रीतिः जायते। वेदव्यासः भगवान् यद्यपि ज्ञाततत्त्वः ब्रह्मवित्, तथापि किमपि हृदये तत्र अपूर्णताप्रतीतिः आसीत्, कापि अपूर्णताप्रतीतिः आसीत्, यया तत्र खिलं यन्मया कृतं तत् खिलमिति भगवता तत्र तप्यते। तच्छ्रुत्वा भगवान् नारदः अवदत्, यथा धर्मादयश्चार्थाः मुनिवर्यानुकीर्तिताः न तथा वासुदेवस्य महिमा हि अनुवर्णितः इति। यथा धर्मविषयकं ज्ञानं भवद्भिः दत्तं महाभारते बहु चर्चा कृता धर्मविषयक। राजधर्मम् अधिकृत्य, ब्राह्मणधर्मं, वर्णाश्रमधर्मम् अधिकृत्य, स्त्रीधर्मम् अधिकृत्य सर्वं तत्र चिन्तितम्। अर्थविषयेपि वयं जानीमः, तत्र अर्थविषये एव तत्र महाभारतयुद्धमभवत्। सर्वं तत्र संवदितं, तथापि व्यासस्य तत्र तृप्तिः नासीत्, यतः भगवत्कथा न विस्तरशः प्रतिपादिता। यथा धर्मादयश्च अर्थाः मुनिवर्या अनुकीर्तिताः न तथा वासुदेवस्य महिमा हि अनुवर्णितः। वासुदेवस्य महिमा न अनुवर्णितः। वासुदेवस्य महिमा भारते न अनुवर्णितः वा इति पृच्छामश्चेत् अनुवर्णितः, तथापि भगवत्कथा एव वक्तव्या, न किमपि अन्यत्। ततो अन्यथा किञ्चन विवक्षतः पृथक् दृष्टिः जायते। भगवतः अन्यत् किञ्चित् वस्तु अस्ति इति वक्ष्यामश्चेत् पृथक् दृष्टिः जायते। तेन वाताहतनौः इव आस्पदं न लभते मनः। मनः चञ्चलं भवति। मनसः शान्तिः आवश्यकं चेत् एकमेव अद्वितीयमिति पुनः पुनः शास्त्रेभ्यः श्रोतव्यं, गुरुमुखात् श्रोतव्यं। सर्वत्र सर्वदा
मनः भगवति एव निवेशितव्यम्। एवं तद्बुद्धयः तदात्मानः तन्निष्ठाः तत्परायणाः इति भगवन्तमेव ध्यात्वा कालं नयामश्चेत् मनसः शान्तिः भविष्यति। तस्मात् भगवान् नारदः भगवन्तं व्यासम् एवम् अवदत् यत् भवन्तः समाधौ स्थित्वा भगवत्कथां ध्यायन्तु। समाधिना अनुस्मर भगवत्कथां। ततः परं भगवतः कृष्णस्य कथां परमात्मतत्त्वम् एव प्रतिपादयन् एकं पुराणं लिखन्तु। तेन भवतां शान्तिः भविष्यति, कृतकृत्यता भविष्यति, धन्यता भविष्यति। तच्छ्रुत्वा भगवान् वेदव्यासः बाढमित्युक्त्वा भगवतः नारदस्य वचनानि शिरसा प्रणम्य स्वीकृत्य ततः परं ध्याननिष्ठः बभूव, समाधिनिष्ठः बभूव, समाधौ मग्नः बभूव। ततः परं तस्य हृदये काचित् भक्तिनदीप्रवाहः, कश्चित् भक्तिनदीप्रवाहः अभवत्। भगवद् अनुभूतेः स्रोतः, तदेव भागवतं नाम। यतः आचार्य भगवत्पादाः वदन्ति नित्यानन्दसुधानिधेः अधिगतः सन्नीलमेघः सताम् औत्कण्ठ्यप्रबलप्रभञ्जनभरैः आकर्षितो वर्षति विज्ञानामृतमद्भुतं निजवचोधाराभिराराधितं चेतश्चातकचेन्न वाञ्छसि तृषाक्रान्तोऽसि सुप्तोऽसि किम्। अयं श्लोकः भागवतशास्त्रमधिकृत्यैव कृष्णकथामधिकृत्यैव। तत्र आचार्यभगवत्पादाः वदन्ति यद् एकः नीलमेघः आगच्छति आकाशे। सः मेघः न साधारणः मेघः, एषः नित्यानन्दसमुद्रात् जलं पीत्वा आगच्छति। नित्यानन्दसमुद्रात् जलं पीत्वा उड्डयते गगनं। तत्र प्लवमानः यत्र कुत्रापि गन्तुं शक्यते, परन्तु भक्तानां तत्र व्याकुलता अस्ति। भगवत्साक्षात्कारार्थं दाहः अस्ति। तस्य शक्त्या, तस्य दाहस्य शक्त्या कश्चिद् वायुः भवति, प्रभञ्जनः। तेन प्रभञ्जनेन आकर्षणं कृत्वा एषः मेघः अत्र नीतः। सः वर्षति, सलिलं वर्षति। कीदृशं सलिलं? नित्यानन्दसुधानिधेरधिगतः सन्नीलमेघः सताम् औत्कण्ठ्यप्रबलप्रभञ्जनभरैः आकर्षितो वर्षति सलिलं विज्ञानामृतमद्भुतम्। अद्भुतं विज्ञानामृतं वर्षति। भागवतम् ईदृशं विज्ञानामृतं श्रीमद्भागवतं। श्रीमद्भागवते किमस्ति? विज्ञानामृतं। विज्ञानामृतम् इत्युक्ते किं? विज्ञानम् इत्युक्ते भगवान् इत्यर्थः, न तु केवलं पुस्तकज्ञानं। विज्ञानरूपो भगवान् यतोऽसौ अशेषमूर्तिः न तु वस्तुभूतः इति विष्णुपुराणे अस्ति।
भगवतः स्वरूपं किम् इति पृष्टे विज्ञानरूपो भगवान् यतोऽसौ अशेषमूर्तिः न तु वस्तुभूतः। भगवतः स्वरूपं विज्ञानमेव, ज्ञानमेव, शुद्धबोधस्वभावः। सः सत्यस्वरूपः। तस्मादेव श्रीमद्भागवतं सत्यं परं धीमहि इति आरभ्यते। इदं भागवतशास्त्रं परमहंससंहिता भगवता व्यासेन अस्माकं दत्तम्। महानिधिः। अनेन अनुग्रहेण भगवान् व्यासः सर्वेषां मुमुक्षुजनानां मोक्षमार्गम् अपावृणोत्। मोक्षमार्गपन्था अस्माकम् अपावृतं दृश्यते श्रीमद्भागवतरूपेण। न केवलं भागवतरूपेण, भगवद्गीता अपि। शास्त्रद्वयमेव अलम् अस्माकं मुक्त्यै। यदि भागवतं भगवद्गीतां पठामः, शास्त्रं जानीमः। भागवतं पठामश्चेत् भक्तिः भवति, तत्र भक्तिः सञ्जायते। तस्मात् भागवतं गीता एकं शास्त्रं देवकीपुत्रगीतम् इति वचनमस्ति। सर्वं तत्र व्यासभगवता एव दत्तं। तस्मात् भगवतः वेदव्यासस्य अनुग्रहं स्मृत्वा स्मृत्वा तस्य ध्यानं कृत्वा तस्य पूजां कृत्वा अस्मिन् दिने गुरु पौर्णमी दिने व्यासजयन्ती शुभदिने अस्माकं जीवितमपि अस्माकं जनिः धन्यतामापद्यते। वयं धन्याः भवेम। तस्मात् व्यासपूजा कर्तव्या गुरुपौर्णमी दिने। वेदव्यासः एवमेव भगवान् शङ्करः दक्षिणामूर्तिरूपेण तत्र ज्ञानं तनोति। तस्यापि पूजा कर्तव्या। भगवान् परमेश्वरः दक्षिणामूर्तिरूपेण, दक्षिणा इत्युक्ते ज्ञानम् इत्यर्थः। ज्ञानप्रदायकः मूर्तिः दक्षिणामूर्तिः। भगवतः मूर्तिः इत्युक्ते स्त्रीलिङ्गशब्दः। एषा मूर्तिः, एवं खलु। शम्भोर्मूर्तिः चरति भुवने शङ्कराचार्यरूपा इति। परमेश्वरस्य मूर्तिः शङ्कराचार्य। दक्षिणामूर्तिरूपेण एव भगवान् सनकसनन्दनादीन् मौनेन उपदेशं कृतवान्। मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं। पुनः शङ्कराचार्यरूपेण मौनं त्यक्त्वा मौनं वटविटपिनोर्मूलतो निष्पतन्ति शम्भोर्मूर्तिः चरति भुवने शङ्कराचार्यरूपा इति। भगवान् दक्षिणामूर्तिः मौनं त्यक्त्वा आचार्यभगवत्पादरूपेण भूमौ अवातरत्। एवम् अवतारं कृत्वा बहूनि पुस्तकानि अस्माकं भगवत्पादैः दत्तं, बहूनि शास्त्राणि दत्तं, बहवः ग्रन्थाः तैः विरचिताः सन्ति। प्रस्थानत्रयाणां भाष्यम्, उपनिषदां भाष्यं, गीतायाः भाष्यं, एवं ब्रह्मसूत्राणां भाष्यं। न केवलं भाष्यरचनेन समाप्तः,
बहवः प्रकरणग्रन्थाः अपि तैः अनुगृहीताः दृश्यन्ते। न भाष्यग्रन्थाः प्रकरणग्रन्थाः एव, बहूनि स्तोत्राणि, विष्णुपराणि स्तोत्राणि, शिवपराणि स्तोत्राणि, बहवः श्लोकाः विरचिताः भगवत्पादैः। तेन पामरजनाः अपि भगवन्तम् आराधितुं पारयन्ति। भजगोविन्दमित्यस्ति कृतिः, सुललिता इयं कृतिः। तस्य पठनेनैव अस्माकं जीवनं कथं स्यात्, किं कर्तव्यं, भगवद्भजनं कथं कर्तव्यम् इत्यादि अस्माभिः ज्ञातुं शक्यते। मोहमुद्गरः इति नाम्ना प्रथिता इयं कृतिः, इयं रचना। मोहमुद्गरः इत्युक्ते मोहः भ्रमः, विषयेषु आशा। मरुमरीचिका कल्पः। मरीचिका, तत्र मरुभूमौ जलं दृश्यते। यदि तत्र गत्वा परीक्षां क्रियते चेत् तत्र जलं नास्ति, केवलं पुलिनमेव अस्ति, तत्र जलं नास्ति। तत्र जलस्य भ्रमः अभवत्। एवं लौकिकजीविते अपि विषयेषु भ्रमः अस्ति, विषयेषु सुखमस्ति इति भ्रमः, शोभनाध्यासः इत्युच्यते। रागः जायते, द्वेषः अपि जायते। तस्मात् विषयान् ध्यायतश्चित्तं विषयेषु विषज्यते। विषयध्यानं कृत्वा कृत्वा चित्तं तत्रैव गच्छति, तत्रैव लग्नं भवति। तेन महान् कष्टः, महान् क्लेशः भवति। विक्षेपः जायते, चित्तविक्षेपः जायते। चित्तविक्षेपेण शान्तिः अपि तिरोधीयते। तस्मात् भगवत् भक्तिः कदा स्यात् इति ज्ञातुम् आशा अस्ति चेत् भजगोविन्दमेव अलम्। तस्मात् भगवत्पादानाम् इयं कृतिः भजगोविन्दं मोहमुद्गरः अस्माकं महान् अनुग्रहः। पामरजनाः अपि पठितुं शक्यन्ते, तैरपि ज्ञातुं शक्यते। पण्डिताः तावत् उपनिषत् भाष्याणि पठन्तु, सूत्रभाष्यं वा पठन्तु। परन्तु सामान्यः जनः अपि तत्र यदि स्वयम् उद्धर्तुम् इच्छति चेत् तस्य सामान्याः ग्रन्थाः, स्तोत्राणि बहूनि सन्ति। सर्वं तत्र भगवत्पादानाम् अनुग्रहः। परमेश्वर एव, दक्षिणामूर्तिरेव भगवत्पादरूपेण अवतारं कृत्वा अस्मान् अस्माकम् अनुग्रहं कृतवन्तः। ततः परं बहवः आचार्याः आगतवन्तः। अस्माकम् एकशताब्दात् पूर्वं श्रीरामकृष्णपरमहंसः आसीत्, स्वामी विवेकानन्दः आसीत्। भारतदेशस्य उद्धारणं तैः अभवत्। ततः परं तेपि शङ्करसम्प्रदाये एव आगतवन्तः। ततः परं भगवान् रमणमहर्षिः, ज्ञानभास्करः, जाज्वल्यमानः, अरुणाचलक्षेत्रे आसीत्। अस्माकमपि कृतकृत्यता, धन्यता, ज्ञानस्फूर्तिः भगवतः अनुग्रहेणैव जातः।
तस्मात् भगवन्तं रमणमहर्षिं तत्र ध्यात्वा भगवतः तत्र उपदेशः तावत् बहवः अस्माभिः तत्र द्रविडभाषायाम् आङ्ग्लभाषायां च प्रकाशिताः सन्ति, किन्तु अत्र गीर्वाणभाषया अपि वक्तव्यं किल। भगवतः उपदेशस्य सारः एषः, हृदयकुहरमध्ये केवलं ब्रह्ममात्रं हि अहमहमिति साक्षात् आत्मरूपेण भाति। हृदि विषमनसा स्वं चिन्वता मज्जता वा पवनचलनरोधाद् आत्मनिष्ठो भवत्वम् इति। एषः उपदेशः भगवतः रमणमहर्षेः रमणगीतासु द्वितीये अध्याये आगच्छति। भगवता एव लिखितोऽयं श्लोकः। हृदयकुहरमध्ये इत्युक्ते हृदयम् इति उपनिषत् प्रसिद्धं वर्तते शब्दः। हृदि अयम् इत्युच्यते चेत् हृदि तत्र बैन्दवस्थाने अयम् एषः आत्मा प्रकाशते, तस्माद् हृदयम् इति उपनिषद् वदति। भगवान् तावद् हृदयमेव भगवतः स्वरूपमिति वदति। भगवान् रमणः वदति हृदयमेव भगवतः स्वरूपं, ते हृदयं नाम इति। अरुणाचल ते हृदयं, ते नाम हृदयमेव, हृद् एव अयमिति। तत्र हृदये हृदयं तत्र रक्तचङ्क्रमणं हृदयं नास्ति, मस्तिष्कमपि नास्ति। हृदयम् इत्यस्य को अर्थः? हृदयं तावत् यत्र अस्माकम् अहम् अहम् इति अनुभूतिः जायते, यत्र अहम् अहम् इति स्फूर्तिः अस्माभिः अनुभूयते, तत् स्थानमेव हृदयम्। अध्यात्मविचारस्य, अध्यात्मसाधनायाः, ध्यानस्य परमं प्रयोजनम् अस्य स्थानस्य लाभः। भगवद्गीतायाम् 18 अध्याये समाप्तिसमये भगवान् वदति स्थानं प्राप्स्यसि शाश्वतम् इति। हृदयं तावत् शाश्वतं स्थानं, मनः न शाश्वतं स्थानं, शरीरं न शाश्वतं स्थानं। शरीरं जाग्रति एव अस्ति, मनः स्वप्नेपि अस्ति, परन्तु सुषुप्तौ शरीरमपि नास्ति, मनः अपि नास्ति, परन्तु किमस्ति तत्र? तत्र सुखमेव आसीत् अस्माकं। तस्मात् प्रतिदिनं स्वापादुत्थाय सुखमहमस्वाप्सं न किञ्चिदवेदिशमिति सर्वेऽपि वदन्ति। तत्र सुखमहमस्वाप्समिति प्रतीतिः अस्ति। तत् सुखं कुतः जातं? हृदयादेव। तत्र मनः, सर्वाणि इन्द्रियाणि च हृदये लीयन्ते। इन्द्रियाणि तावत् तत्र विषयाः इन्द्रियेषु लीयन्ते, इन्द्रियाणि मनसि लीयन्ते, मनः बुद्धौ लीयते, बुद्धिः महत्तत्वे लीयते, महत्तत्वं हृदये लीयते। हृदयमेव आत्मस्थानम्। हृदयमेव आत्मस्थानं। हृदये अहम् अहमिति ब्रह्मैव भाति। हृदयकुहरमध्ये, कुहरम् इत्युक्ते गुहा। तत्र काचित् गुहा अस्माभिः न भावनां कर्तुं शक्यते, परन्तु तत् कविकल्पना, ऋषिकल्पना। तत्र हृदयगुहासु, हृदयगुहायां ब्रह्मैव अहम् अहम् इति स्फुरति। यद् अत्र हृदये अहम् अहम् इति स्फुरति, तस्य स्वरूपं वयं जानीमश्चेत्, यदि तत्र अहं कोऽहम्, अहमित्यस्य स्वरूपं किम् इति
मार्गणं कुर्मः चेत् तत्र अहङ्कारः हृदये लीयते, तत्र अन्यः कश्चित् स्फुरति। तत् न अहङ्कृतिः किन्तु परमपूर्णसत् ब्रह्मैव तत्र अहम् अहमिति स्फुरति। दक्षिणामूर्तिस्तोत्रे भगवान् भाष्यकारः वदति, बाल्यादिष्वपि जाग्रदादिषु तथा सर्वासु अवस्थास्वपि व्यावृत्तासु अनुवर्तमानम् अहम् अहमिति अन्तःस्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये इति। तत्र बाल्य कौमार यौवन वार्धक्यादि अवस्थासु व्यावृत्तासु एषा अनुभूतिः, एषा संवित् अहम् अहम् इति अनुवर्तमाना वर्तते। अयं बोधः तत्र सर्वदा सर्वासु अपि अवस्थासु अनुवर्तमानः, न तत्र कोऽपि विकारः तस्मिन्। अहं स एव यः बाल्ये आसीत् स एव इदानीं यौवने अस्मि, एषः एव तत्र वार्धक्येऽपि भविष्यति। तत् अहम् इति बोधः तत्र विकारीणां सर्वविकारवेत्ता अपि सः नित्यम् अविकारः, विकाररहितः, अपरिणामी वर्तते, एकरूपः वर्तते, एकरसस्वरूपः वर्तते। तस्मात् तस्य अहंबोधस्य स्वरूपज्ञानेन ब्रह्मज्ञानं भवेत्, ब्रह्मज्ञानमपि भवति। अहम् इत्यस्य स्वरूपं किम् इति विचार्यमाणे तत् शरीरं न अहमिति वदति, मनः अहमिति न वदति, शरीरं नाहं, मनः नाहं, बुद्धिः नाहं, अहङ्कारोऽपि नाहम्। एवं निषिध्यमाने सति किमवशिष्यते? काचित् संविदेव अवशिष्यते, बोधः अवशिष्यते, शुद्धं शिवम् अवशिष्यते, अद्वयं तत्त्वम् अवशिष्यते। तदेव ब्रह्मशब्देन श्रुतिभिः व्यपदिष्टः, तदेव ब्रह्मशब्देन श्रुतिभिः व्यपदिष्टं, तदेव हृदये अहम् अहमिति भासते, प्रकाशते। तस्य ज्ञानेन अस्माकं जीवितं धन्यं भवति, धन्यं भविष्यति। इदानीमपि तदेव अस्ति, तस्मात् इदानीमपि अस्माकं जीवितं धन्यमेव। अज्ञानेन वयम् अहं शरीरम्, अहं देहः इति अस्माकं तत्र मोहः वर्तते। तत्त्वज्ञानेन गते मोहे संसारोऽपि न स्यात्, केवलं ब्रह्मानुभव एव स्यात्। तस्य अनुभवस्य मूलं कारणं गुरुकृपैव। भज गोविन्दे भगवान् शङ्करः वदति, गुरुचरणाम्बुज निर्भरभक्तः संसाराद् अचिरात् भवमुक्तः इति। गुरुचरणाम्बुजे यदि निर्भरा भक्तिः, तत्र दृढा भक्तिः यदि भवतां स्यात् तर्हि संसारात्, संसारः इत्युक्ते क्लेशः, संसारः इत्युक्ते क्लेशराशिः, क्लेशपरम्परा, दुःखपरम्परा। तस्मात् अस्माकं विमुक्तिः स्यात् सुलभेन, अंजसा स्यात्, अंजसा विमुच्येम। गुरुकृपया अंजसा वयं विमुच्येम इति न कोऽपि सन्देहः। तस्य भगवतः अनुग्रहः आवश्यकः, गुरोः अनुग्रहः आवश्यकः। साधकस्य भगवान् गुरुः एव। भागवते तावत् तत्र अस्ति गुरुदेवतात्मा इति। भक्तः कीदृशः? सः गुरुदेवतात्मा, तस्य गुरुः एव देवता, गुरुः एव आत्मा।
ईदृशी गुरुभक्तिः यदि स्यात् तर्हि तस्य अचिरात् संसारात् मुक्तिः भविष्यति एव, शान्तिः भविष्यति एव, धन्यता भविष्यति एव। एवं गुरुस्मरणेन वयं धन्याः। इदानीम् एषः दिवसः अस्माकं पुरुपुण्यजातः इति वक्ष्यामि। यतः गुरोः स्मरणम् अभवत्। तत्र भगवान् नारदः वदति भागवते, स्मरन्तः स्मारयन्तश्च मिथो अघौघहरं हरिं भक्त्या संजातया भक्त्या बिभ्रति उत्पुलकां तनुं। भक्तिः तत्र गात्रेषु पुलकः जायते भक्त्या। चित्त आर्द्रीभावमपि भवति। चित्त आर्द्रीभावं वपुषि च पुलकं हर्षबाष्पं सर्वं भक्त्या भवति। सा भक्तिः गुरोः चरणस्मरणेनैव अस्माकं स्यात् इति कारणेन वयम् अद्य धन्याः जाताः। भगवतः सद्गुरोः अनुग्रहः सर्वेषां भवतु इति सम्प्रार्थ्य साञ्जलिबद्धं विरमामि। हर नमः पार्वतीपतये, हर हर महादेव।